सहस्राशीरेखा पुरुखाः सहस्राक्षाः सहस्रपाद स भूमिग्गो सर्पतस्पृतवात्यतिष्ठद्दशाङ्कुराम् पुरुख एवेदग्गो सर्पञ्जद्भूतञ्जच्च भाव्यम् ऊतामृतत्वस्येषानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्यायांश्च पुरुखाः पादोऽस्यभ्यशवा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयितपुरुखाः पादोऽस्येहा भवत् पुनः ततो बिखरामत्साशनानाशने अभि ततो विराजो अधिपुरुखाः स जातो अत्यार्च्यात पश्चाद्भूमिमथो पुराः तस्माद्यज्ञात् सर्पहूताः सम्भ्रेतां परेखादाज्याम् पशुस्तांश्चकरे पायव्यानारण्याग्राम्याश्च जे तस्माद्यज्ञात् सर्पहूत अरेचाः सामानि जदनीरे छन्दागोषि जदनीरे तस्माद्याजुस्तस्मादजायत तस्मादशवा अजायन्त जे केचो भयादताः गावो जदनीरे तस्माज्जाता अजावयाः तञ्जदयाम्बारे हि क्षिपरोक्षन् पुरुखाञ्जातामग्राताः तेन देवा आयजन्त साध्या रेखायश्च जे जत्पुरुखां व्यदधुः कतिधाव्यकल्पयन् मुखां किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्याः कृताः ऊरुदस्य जद्वैश्याः पद्भ्याग्गो शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोतराद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षज्ञो शीर्षणोर्ध्यौः समवर्तत पद्भ्यां भूमिर्दिशाः श्रोतरात् तथा लोकान् आकल्पयन्
जज्ञामातान्नवाता पासान्तोऽस्यासीदाज्यङ्गिरि खमा इधमाः शारद्धावीः सप्तास्यासान्पारिधाय स्त्रीः सप्तासामेधाः क्रेताः देवा जद्यज्ञान्तान्नवाना आबध्नान् पुरुखां पाशोम्मा जज्ञेना जज्ञामाया जानता देवास्तानि धर्माणि पराथमान्यासन्न तेहानाकां महिमानाः सचन्ता जतरा पूर्वे साध्याः सन्ति देवाः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारामार्द्राञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमान् देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षुत्पिपासामलान् ज्येष्ठामलक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वान्निर्नुद मे गृहात् गन्धद्वारान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशाः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन् स्निग्धानि चिक्लीतवस मे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः
ताम् आवह जातवेदो लक्ष्मीमनपगामिनीम् यस्याम् हिरण्यम् प्रभूतम् गावो दास्योऽश्वान् विन्देयम् पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहम् सूक्तम् पञ्चदशर्चम् च श्रीकामः सततम् जपेत् पद्मानने पद्मऊरु पद्माक्षि पद्मसम्भवे तन्मे भजसि पद्माक्षि येन सौख्यम् लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनम् मे जुषताम् देवि सर्वकामांश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोऽनुकूले त्वत्पादपद्मम् मयि सन्निधत्स्व पुत्रपौत्रधनम् धान्यम् हस्त्यश्वादिगवेरथम् प्रजानाम् भवसि माता आयुष्मन्तम् करोतु मे धनमग्निर्धनम् वायुर्धनम् सूर्यो धनम् वसुः धनमिन्द्रो बृहस्पतिर्वरुणम् धनमस्तु ते वैनतेय सोमम् पिबतु वृत्रः सोमम् धनस्य सोमिनो मह्यम् ददातु सोमिनाः न क्रोधो न च मात्सर्यम् न लोभो न शुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् श्रीसूक्तम् जपेत् सरसिजनिलये सरोजहस्ते धवलतराम् शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यम् विष्णुपत्नीम् क्षमाम् देवीम् माधवीम् माधवप्रियाम् लक्ष्मीम् प्रियसखीम् देवीम् नमाम्यच्युतवल्लभाम् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् आनन्दः कर्दमः श्रीदश्चिक्लीत इति विश्रुताः ऋषयः श्रियः पुत्राश्च श्रीर्देवीर्देवतामताः ऋणरोगादिदारिद्र्यम् पापक्षुदपमृत्यवः भयः शोकमनस्तापा नश्यन्तु मम सर्वदा या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यम् सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौपाशमभीतिमुद्राम् करैर्वहन्तीम् कमलासनस्थाम् बालार्ककोटिप्रतिभाम् त्रिनेत्राम् भजेऽहमाद्याम् जगदीश्वरीम् ताम् लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेववनिताम् लोकैकदीपाङ्कुराम् श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम् श्रीर्वर्चस्वमायुष्यमारोग्यमाभिधाच्छोभमानम् महीयते धनम् धान्यम् वशुम् बहुपुत्रलाभम् शतसंवत्सरम् दीर्घमायुः ॐ नमस्ते रुद्ररामान्यवूतोता इखावे नमः बाहुभ्यामुतते
ते रुद्रा शिवा तानो राघोरापापकाशिनी तायानस्तन्वा शान्तामाया गिरिशान्ताभिचाकाशीः जामेखुङ्गिरिशान्तहस्ते बिभर्ह्यस्तावे शिवाङ्गिरितराताङ्कुरुमा हिग्गुंसीः पुरुखं जगत शिवेन वाचा सात्वा गिरिशाच्छाबदामसि जथानः सर्पामिज्जागादायक्षमग्गो सोमाना असत अध्यावोचादाधिवक्ता परथामो दैव्योऽभिखाक आहिंश्च सर्पाञ्जाम्भायान् सर्पाश्च जातो धान्यो धराचिः परासुव असौजस्तामरो अरुण उत बभ्रो सोमाङ्गलः चैनग्गो रुद्रा अभितो दिक्षशरिताः सहस्रशो वैखाग्गुहेड इमहे असौजो वसर्पति नीलग्रीवो विलोहितः ऊतैनाङ्गोपा अदृशरान्नादृशरान्नोदाहार्जाः सदृष्टो मृडायातिनाः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अथोजे अस्या सतवानो हन्तेभ्यो करन्नमः रामोञ्च धन्वनस्त्वामुभयो रार्त्न्योर्ज्याम जाश्च ते हस्त इखवः पराता भगवो बप विजयान्धनुः कपर्दिनो विशल्यो बाणवां उत अनेशान्नस्य जा इखव आभूरस्य निखाङ्गाधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तायास्मान् विश्वतस्तवामायक्षमाया परिभुजा हरिते धन्वानो हेतिरस्मान् वृणक्तोऽभ्यशवाताः अथो ज इखोधिस्तवारे असमान्निधे हिताम् आवतत्याधानुष्टवग्गो सहस्राक्षसते क्षुधे निशीर्जशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यान्तवधन्वने मानो महान्तमुतमानो अर्भकम्मान उक्षन्तमुतमान उक्षितम् मानो
धीः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्रारीरिखाः मानस्तोके दानाये मान आयुखिमानो गोखुमानो अश्वे खुरीरिखाः मानो धीरानृतराभामिनो बधीरे हाविखमान्ताः सदामितवाः वामहे हरिः ॐ। अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुत विश्वदेवैः अहं मित्रावरुणो भाबिभर्म्यहमिन्द्राग्नी अहमश्विनोभा अहं सोममाहनसं बिभर्म्यहं त्वष्टारमुतपूषणं भगम् अहं दधामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्री सङ्गमने वसूनां चिकितुषे प्रथमा यज्ञियानाम् तां मा देवा व्यदधुः पुरुत्रा भूरिस्थात्रां भूर्या वेशयन्तीम् मया सोमन्नमत्तियो विपश्यति यः प्राणिति य ईं शृणोत्युक्तम् अमन्तवो मान्तौ पक्ष्यन्ति श्रुधिः श्रुतश्रद्धिवन्ते वदामि अहमेव स्वयमिदं वदामि जुष्टम् देवेभिरुतमानुषेभिः यं कामयेतन्तमुग्रं गृणोमि तं ब्रह्माणन्तं ऋषिं तं सुमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे शरवेहन्तवाउ अहञ्जनाय समदं गृणोम्यहं द्यावा पृथिवी आविवेश अहं सुबे पितरमस्य मूर्धन्ममयोनिरप्स्वा अन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वोतामून्द्यां वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यै तावती महिना सम्बभूव ॐ। उदुत्यञ्जातवेदसं देवं वहन्ति केतवाः दृशे विश्वाय सूर्यम् अपत्येतायवो यथा नक्षत्रायन्त्यक्तुभिः सूराय विश्वचक्षसे अदृश्रमस्य केतवो विरश्मयोजनाम् अनु भ्राजन्तो अग्नयो यथा तरणिर्विश्वदर्शतो ज्योतिष्कृतसि सूर्य विश्वमाभासि रोचनम् प्रत्यङ्गेवानां विशः प्रत्यङ्गुदेशिमानुषान् प्रत्यङ्विश्वं स्वर्दृशे येनापावकचक्षसा भुरण्यन्तम् जनान् अनु त्वं वरुण पश्यसि विद्या मे शिरजस्पृथ्वः मिमानो अक्तुभिः पश्यञ्जन्मानि सूर्य सप्तत्वा हरितो रथे वहन्ति देवसूर्य शोचिष्के संविचक्षण अयुक्त सप्तशुन्ध्युवः सूरो रथस्य नप्त्याः ताभिर्याति स्वयुक्तिभिः उद्वयन्तमसस्परिज्योतिष्पश्यन्त उत्तरम् देवम् देवत्रा सूर्यमगन्मज्योतिरुत्तमम् उद्यन्नद्यमित्रमः आरोहन्नुत्तरान् दिवम्
हृद्रोगम् मम सूर्यहरिमाणम् च नाशय शुकेषु मे हरिमाणम् रोपणाकासु दध्मसि अथो हारिद्रवेषु मे हरिमाणम् निदध्मसि उदगादयमादित्यो विश्वेन सहसा सह विशन्दम् मह्यम् रन्धयन्मो अहन्विषते रथम् ॐ आतून इन्द्रक्षुमन्तम् चित्रम् ग्राभम् सङ्गृभाय महाहस्तेन दक्षिणेन विद्माहित्वा तु विकूर्मिन् तु विदेष्णम् तु विमघम् तु विमात्रमवोभिः न हित्वा शूरदेवानमर्ता सोदित्सन्तम् भीमन्नगाम् वारयन्ते एतोऽन्विन्द्रम् स्तवामेशानम् वस्वस्वराजम् न राधसामर्धिषन्नः प्रस्तोषदुपगासि षच्छ्रवत्सामगीयमानम् अभिराधसा जुगुरत् आनो भरदक्षिणेनाभिसव्येन प्रमृश इन्द्रमानो वसोर्निर्भाग उपक्रमस्वाभरधृषता धृष्णो जनानाम् अदाशूष्टरस्य वेदाः इन्द्रय उनुते अस्ति वाजो विप्रेभिः सनित्वः अस्माभिः सुतम् सनुहि सद्यो युवस्ते वाजा अस्मभ्यम् विश्वश्चन्द्राः वशैश्च मक्षूजरन्ते ॐ जुञ्जाते मान ऊता जुञ्जाते धियो विपरा विपरस्या बृहतो विपश्चिताः विहोतरा ददे वायुना विदेक इन्नमहि देवस्या सावितोः पारिष्टोतिः स्वाहा इदं विष्णुर्विचक्रामेत्रेधा निदधे पादम् सामूढमस्या पाग्मुसुरे स्वाहा ईरावती धेनुमतिः भूतग्गो सोयावासिनी मानवे दाशस्याभ्यस्कभनारो दासी भीषणावेते दाधर्था पृथिवी माभीतो मायोखैः स्वाहा देवश्रुतौ देवे खवा घोखातां पराची प्रेतामध्वारां कल्पायन्ति ऊर्ध्वञ्जन्यान्नायतां मा जिह्वारातां मा स्वाङ्गोष्ठामा वदतां देवी दुर्जे आयुर्मा निर्बाधिष्टां पराजाम्मा निर्बाधिष्टामतरारामे धाम बर्खमन् पृथिव्याः विष्णोर्नोकां बीर्जा निपदावोचञ्जाः पार्थिवा निब्बीमा मे राजा गुंसी जो अस्काभाया दुत्तारग्गो साधस्थां
ते चकरामानस्त्रे धोरुगायो विष्णवे तवा जीवो विष्ण उत वा पृथिव्या महो वा विष्ण उरोरान्तरिक्षात् उभाहि हस्तापसूना प्रेणस्वा परायच्छा दक्षिणादोता सव्याद्विष्णवे तवा परा तद्विष्णुस्तावाते बीर्जेणामृगो नाभीमाहाकुचारो गिरिष्ठाः जस्यो रुखुत्तरे खुब्बिकरामाणे खवाधिक्षीयन्ति भुवाना निभ्यशवा विष्णोराराटामासि विष्णोः श्नत्रे स्थो विष्णोः स्योरासि विष्णोर्ध्रुवोऽसि वैष्णवामासि विष्णवे तवा अग्निर्मा पातु वसुभे पुरस्तात् तस्मिन् क्रमे तस्मिन् श्रयेताम्बूलं ब्रह्मी समारक्षतु समागोपायतु तस्मात्मानं परिदधे स्वाहा वायुर्मान्तरिक्षेणैतस्यादिशः पातु तस्मिन् क्रमे तस्मिन् श्रयेताम्बूलं ब्रह्मी समारक्षतु समागोपायतु तस्मात्मानं परिदधे स्वाहा सोमो रुद्रैर्दक्षिणाया दिशः पातु तस्मिन् क्रमे तस्मिन् श्रयेताम्बूलं ब्रह्मी समारक्षतु समागोपायतु तस्मात्मानं परिदधे स्वाहा वरुणो मादित्यैरेतस्या दिशः पातु तस्मिन् क्रमे तस्मिन् श्रयेताम्बूलं ब्रह्मी समारक्षतु समागोपायतु तस्मात्मानं परिदधे स्वाहा सूर्यो माद्या वा पृथिवीभ्यां प्रतीच्या दिशः पातु तस्मिन् क्रमे तस्मिन् श्रयेताम्बूलं ब्रह्मी समारक्षतु समागोपायतु तस्मात्मानं परिदधे स्वाहा आपो मौषधे मतिरेतस्या दिशः पान्तु तासु क्रमे तासु श्रयेताम्बूलं ब्रह्मी तामारक्षन्तु तामागोपायन्तु ताभ्यः आत्मानं परिदधे स्वाहा विश्वकर्मा मा सप्तर्षिभिरुदीच्या दिशः पातु तस्मिन् क्रमे तस्मिन् श्रयेताम्बूलं ब्रह्मी समारक्षतु समागोपायतु तस्मात्मानं परिदधे स्वाहा इन्द्रो मामरुत्वा नेतस्या दिशः पातु तस्मिन् क्रमे तस्मिन् श्रयेताम्बूलं ब्रह्मी
समारक्षतु समागोपायतु तस्मात्मानं परिदधे स्वाहा प्रजापतिर्मा प्रजनो नवंसः प्रतिष्ठाया ध्रुवाया दिशा पातु तस्मिन् क्रमे तस्मिन् श्रयेतां पुरं प्रैमि समारक्षतु समागोपायतु तस्मात्मानं परिदधे स्वाहा बृहस्पतिर्मा विश्वैर्देवैरूर्ध्वाया दिशा पातु तस्मिन् क्रमे तस्मिन् श्रयेतां पुरं प्रैमि समारक्षतु समागोपायतु तस्मात्मानं परिदधे स्वाहा ॐ सन्ना इन्द्राग्ने भवतामवो विषन्न इन्द्रावरुणारातव्या शमिन्द्रा सोमा सुविताय संयोषन्न इन्द्रा पूषणा वाजसातौ शन्नो भगस्तमूनः शंसो अस्तु शन्नः पुरन्धिः सन्तु रायः शन्नः सत्यस्य सुयमस्य शंसः शन्नो अर्यमा पूरुजातो अस्तु शन्नो धाता समुधर्तानो अस्तु शन्न उरुचे भवतु स्वधाभिः शन्रोदसे बृहते शन्नो अदृशन्नो देवानां सुहवान् सन्तु शन्नो अग्निर्ज्योतिरनीको अस्तु शन्नो मित्रावरुणावश्विनासन् शन्नः सुकृतां सुकृतानि सन्तु शन्न इशिरो अभिवातु वातः शन्नो द्यावा पृथिवी पूर्वहूतौ समन्तरिक्षं दृशयेनो अस्तु शन्न ओषधीर्वनिनो भवन्तु शन्नो रजसस्पतिरस्तु जिष्णुः शन्न इन्द्रो वसुभिर्देवो अस्तु समादित्येभिर्वरुणस्तु शंसः शन्नो रुद्रो रुद्रेभिर्जलाशः सन्नस्त्वष्टाग्नाभिरिह शृणोतु शन्नो सोमो भवतु ब्रह्म शन्नः शन्नो ग्रावाणः समुशन्तु यज्ञाः शन्नः स्वरूणां हितयो भवन्तु शन्नः प्रसवाः संवस्तु वेदिः शन्नः सूर्य उरुचक्षा उदेतु शन्नो भवन्तु प्रदिशश्चतस्रः शन्नः पर्वता ध्रुवयो भवन्तु शन्नः सिन्धवः समुसन्त्वापः शन्नो अदितिर्भवतु व्रतेभिः शन्नो भवन्तु मरुतस्वर्गाः
शन्नो विष्णुः समूपूषा नो अस्तु शन्नो भवित्रं संवस्तु वायुः शन्नो देवः सवितात्रायमाणः शन्नो भवन्तु शसो विभाति शन्नः पर्जन्यो भवतु प्रजाभ्यः शन्नः क्षेत्रस्य पतिरस्तु शम्भुः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् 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 ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं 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 पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे
सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे
सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ
त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्
ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्
ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्